ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ಕ್ಷಯ್ಯಜಯ್ಯೌ ಶಕ್ಯಾರ್ತೆ ಇತಿ. ಕ್ಷಯ್ಯಜಯ್ಯೌ ಶಕ್ಯಾರ್ತೆ ಯಾಂತಾದೇಶನಿಪಾತನಾರ್ಥಂ ಇದಂ ಇತ್ಯುಕ್ತವಂತಃ. ಯಾಂತಾದೇಶನಿಪಾತನಾರ್ಥಂ ಅತ್ರ ಸೂತ್ರೆ ಯದ್ಯಪಿ ಕ್ಷಿ ಇತಿ ಧಾತುಃ ಕ್ಷೀಕ್ಷಯೇ ಇತಿ एवं जीजये इत्यस्ति धातुः. अनयोः धात्वोः यत् प्रत्यये सति अचो यत् इति सूत्रेण यत् प्रत्यये सति क्षि या जी या इत्यवस्थायां तत्र सार्वधातुक आर्धधातुकयोः इति गुणे क्षे या जे या इत्यवस्थायां अत्र अयादेशः इष्टः अस्माकं, परन्तु अयादेशविधायकं सूत्रं किमपि नास्ति. कुतः अत्र जेया क्षेया इत्यवस्थायाम् अयादेशविधायकं सूत्रं वर्तते एचो यवायावः इति. परन्तु तत्र किं वक्ति येचः क्रमात् अय अव आय आव एते स्युः अचिपरे इति वक्ति. अचिपरे एव तत्र विधीयते. अतः परन्तु अत्र अच् नास्ति, यकारः वर्तते. तथा च यकारस्य परे विद्यमानत्वात् कथं तत्र अयादेशः एचो यवायावः इति सूत्रेण इति. भोः तेन न भवति, परन्तु वान्तोयि प्रत्यये इति सूत्रेण भवति खलु इति चेत् भोः तत्र वान्तोयि प्रत्यये इत्यत्र वान्तादेशः उक्तः वर्तते, न तु यान्तादेशः. तत्र यकारादौ प्रत्यये सति वान्तादेशः भवति. अत्रापि यकारादिप्रत्ययः वर्तते, परन्तु अत्र यान्तादेशः अपेक्षितः. तत्र ओदौ तोः उक्तवन्तः, अत्र तु एकारः विद्यते. अतः वान्तोयि इति सूत्रेणापि अत्र यान्तादेशः न भवति. अतः तत्र निपातनं कृत्वा निर्देशः क्रियते. निपातनं क्रियते यान्तादेशनिपातनार्थम् इदम् इति अत एव वक्ति. निपातनं नाम प्रातिस्विक विधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम् इत्युच्यते. प्रातिस्विक विधिं विना सिद्धप्रक्रियस्य अर्थात् केनापि सूत्रेण कार्यम् अत्र एवं भवति इति वक्तुं न शक्यते. तादृश अवस्थायां महर्षिः सिद्धप्रक्रियां अर्थात् तत्र सिद्धं रूपं सिद्धशब्दस्वरूपस्यैव निर्देशः करोति महर्षिः. तादृशनिर्देशस्य निपातनम् इत्युच्यते इत्यर्थः. तथा च शक्यार्थके यादौ प्रत्यये परे क्षीक्षये जीजये इति धातोः येचः अयु इति यान्तादेशः स्यात् इति विधानम् अत्र फलति इत्यभिप्रायः. तथा च क्षय्य जय्य इति रूपं भवति. क्षय्यः जय्यः इति अस्य अभिप्रायः कः? क्षेतुं शक्यं क्षय्यं, जेतुं शक्यं जय्यम् इति. क्षेतुं जेतुम् इति तत्र विधानं क्रियते. अर्थात् क्षेतुं शक्यम् इति. क्षेतुं शक्यं नाशशक्यं किं वर्तते तस्य क्षय्यम् इत्यर्थः. क्षय्यम् इति वक्ति. इदानीं नाशशक्यं वर्तते. किं नाशशक्यम्? अस्माकं किमपि भवति चेत् घटः वर्तते, तन्नाशशक्यं वर्तते. यदि वयं ताडयामः तर्हि नाशः भवति. नाशशक्यं वर्तते. जेतुं योग्यं जेतुं शक्यं जय्यम् इति. जेतुं शक्यं नाम जेतुं
शक्यः वर्तते चेत् कश्चन इदानीं किं भवति, कश्चन अत्यन्तबालः वर्तते, तादृशबालस्य समीपे वयं यदि क्रीडनं कुर्मः चेत् तत्र वयमेव तत्र जयामः, अतः तस्य पराजयः भवति। अतः अस्माकं शक्यः सः जेतुम्, अतः जय्यम् इति कथयन्ति। तत्र अहं पूर्वमेव उक्तवान्, इदानीम् अस्माकं क्रिकेट् मध्ये यदा तत्र अफ्गानिस्तान् इत्यादि टीम् भवति चेत् जेतुं शक्यं जय्यं तत् टीम् भारतीयानां। यदि आस्ट्रेलिया टीम् भवति चेत् तदा किं भवति, अस्माकं क्लेशः भवति, अतः जेतुं शक्यं नास्ति तत् टीम्, अतः क्षय्यम् इति तत्र व्यवहारः न भवति। यदि पाकिस्तान् भवति चेत् सर्वत्रापि इदानीं वयं तत्र जयम् अनुभवामः, अतः जेतुं शक्यं जय्यं पाकिस्तान् टीम् भवति। परन्तु इण्डिया टीम् यदि आस्ट्रेलिया भवति चेत् तत्र क्लेशः भवति, अतः तत्र जय्यम् इति प्रयोगः करणीयं चेत् किञ्चित् आलोच्य करणीयम् इत्यर्थः। एवं शक्यार्थे किम् इति, शक्यार्थे किम् अर्थात् शक्यार्थे एव एतादृश यान्तादेशः इति कुतः उक्तवन्तः इति चेत्, यदि शक्यार्थं त्यक्त्वा यदि शक्यार्थे इत्यस्य किं प्रयोजनम् इति प्रश्नः। क्षेतुं योग्यं क्षेयं किं भवति, पापं, पापः यद्यपि पापं किं भवति, क्षेयमेव। कुतः तत्र अस्माकं शक्तिः नास्ति, पापस्य क्षयणे अस्माकं शक्तिः, यद्यपि जप तप अनुष्ठानादिकं यदि कुर्मः सम्यक् तर्हि पापक्षयः अपि भवति, क्षेतुं योग्यं वर्तते, परन्तु न शक्यः, वयं तथा न कुर्मः, अतः न शक्यः, अत एव क्षेयम् इति रूपं भवति तदा। एवमेव मनः जेतुं योग्यः परन्तु शक्यः नास्ति तादृश, अतः तत्र जेयम् इति रूपं भवति, न तु तत्र जय्यम् इति रूपं भवति इत्यर्थः। तथा च शक्यार्थकः अत्र यान्तादेशः न भवति इत्यर्थः इति। एवम् अनन्तरं सूत्रं वर्तते क्रय्यस्तदर्थे इति। इदमपि सूत्रं यान्तादेशनिपातनार्थमेव। इदमपि तदर्थं, तदर्थशब्दं व्याचष्टे प्रथमतः, तस्मै प्रकृत्यर्थाय इदं तदर्थम् इति। तस्मै प्रकृत्यर्थाय अर्थात् क्रय्यशब्दे यः क्रीञ् धातुः वर्तते, क्रीञ् धातुः यत्प्रत्ययप्रकृतिभूतः तस्य यः अर्थः अभिधेयः वर्तते, द्रव्यविनिमयरूपः क्रयः, सः प्रकृत्यर्थः इत्यर्थः। तच्छब्देन तस्य परामर्शः क्रियते। तच्छब्देन अर्थात् तदर्थे इत्यस्य तत् इत्यस्ति, तस्मै अर्थः तदर्थः इति। तत्र तच्छब्देन किं क्रियते इत्युक्ते प्रकृत्यर्थः विवक्षितः। प्रकृत्यर्थः नाम क्रीञ् धातुः यत्प्रत्ययप्रकृतिभूतः वर्तते, तस्य यः अर्थः नाम अभिधेयः द्रव्यविनिमयरूपः क्रयः अभिप्राय, क्रयः इति अर्थः, सः प्रकृत्यर्थः भवति। तच्छब्देन स एव विवक्षितः। तस्मै इदं तदर्थम् अर्थात् क्रयार्थं वस्तु इत्यर्थः। तथा च क्रयार्थे वस्तुनि गम्यमाने क्री धातोः, क्रीञ् धातोः यादौ प्रत्यये परे यान्तादेशः अयादेशः भवति इत्यभिप्रायः। अत्रापि पश्यन्तु, क्री इत्यस्ति धातुः, क्रीञ्यति, क्रीञ्यति, क्रीञ् इत्यत्र क्री इति शिष्यते, तत्र यत् प्रत्ययः भवति। यत् प्रत्यये सति क्रिया इत्यवस्थायां सार्वधातुक आर्धधातुकयोः इति सूत्रेण तत्र गुणः भवति। गुणे सति तत्र यान्तादेशः इष्टः क्रेया इत्यवस्थायां,
ಯಾಂತಾದೇಶः परन्तु एचोयवायावः इति सूत्रेण न भवति तत्र अच्परकत्वाभावात् एवमेव वान्तोय इत्यनेन सूत्रेणापि न भवति वान्तादेशस्य तत्र उक्तत्वात् अत्र तु यान्तादेशः अस्माकम् इष्टः वर्तते अतः कथं भवति इति प्रश्ने सति तत्र वक्ति अत्र निपातनं क्रियते अर्थात् प्रातिस्विकविधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम् इत्यर्थः सिद्धस्वरूपस्यैव निर्देशः क्रियते क्रय्य इति अतः अत्र किं एचोयवायवः इत्यादि सूत्रेण न भवति किन्तु अनेन सूत्रेण निपातनं क्रियते इत्यर्थः इति अभिप्रायः तथा च अर्थात् क्रय्यं नाम इदानीम् आपणे किं भवति आपणे क्रेतारः क्रीणीयुः इति आपणे प्रसारितं क्रय्यम् आपणे यदि गच्छामः तर्हि आपणे तावत् किं भवति तत्र तण्डुलं भवति धान्यादिकं भवति तत्सर्वमपि क्रय्यं भवति अर्थात् क्रेतारः क्रीणीयुः इति बुद्ध्या एव तत्र स्थापितं वर्तते परन्तु क्रेयम् अन्यत् भवति क्रेयं नाम इदानीं गृहे तावत् गृहादौ भोजनाद्यर्थं सङ्गृहीतं धान्यादि भवति चेत् अर्हः क्रेतुम् अर्हः वर्तते परन्तु अर्हे अपि तत्र क्रेतुं न शक्यते अतः तत्र क्रय्यं तण्डुलम् इति व्यवहारः कर्तुं न शक्यते गृहादौ तावत् क्रेतुं योग्यं क्रेतुम् अर्हः भवति अतः तत्र क्रेयम् इति प्रयोगः यदा क्रय्यं नाम अस्माकं तण्डुलं धनादिरूपेण धनं दत्वा क्रयणं कुर्मः चेत् तदा एव किं भवति तत्र क्रय्यम् इति प्रयोगः भवति इत्यभिप्रायः एवम् अवगतमिति मन्ये एवम् अनन्तरं वक्ति लोपशाकल्यस्य इति लोपः शाकल्यस्य तत्र अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः अशिपरे इति अत्र यद्यपि हरे येहि विष्णो इह श्रियै उद्यतः गुरौ उत्कः इत्यादौ एचोयवायावः इति सूत्रेण अयादेशः एवम् अवादेशश्च अवु आव् इत्यादेशौश्च भवतः तत्र क्रमेण अयवादेशौ अर्थात् अयवायवादेशेषु कृतेषु यकार वकारयोः वैकल्पिकं लोपं विधत्ते तत्र हरे इह येहि इत्यत्र हरय येहि इति भवति चेत् तदा यकारस्य लोपः भवति विष्णो इह इत्यत्र विष्णवो इह इत्यत्र वकारस्य लोपः भवति स च लोपः वैकल्पिकः वक्ति तद्विधायकं सूत्रं वक्ति लोपशाकल्यस्य इति लोपः शाकल्यस्य द्विपदात्मकं सूत्रम् इदम् अत्र भो भगो अगो अपूर्वस्य योषि इति सूत्रेण अपूर्वस्य इति एवं अशि इति च अनुवर्तते व्योर्लघुप्रयत्न इत्यादि सूत्रेण व्योः इत्यप्यनुवर्तते व्योः इत्यस्य यकार वकारयोः इति वकार यकारयोः इति तथा च वकार यकारयोः इत्यप्यनुवर्तते तथा च अपूर्वस्य इति व्योः इत्यस्य विशेषणं भवति तथा च अवर्णः अत्र अपूर्वः इत्यस्य विग्रहवाक्यम् एवं वर्तते अवर्णः पूर्वः यस्मात् सः अपूर्वः इति अवर्णः पूर्वः यस्मात् सः अपूर्वः अपूर्वस्य वस्य यस्य च वकारस्य यकारस्य च इति प्रत्येकम् अन्वयात् एकवचनं भवति तत्र पदस्य इति अधिकारसूत्रं वर्तते तथा च अवर्णपूर्वयोः तत्र अवर्णपूर्वयोः पदान्तयोः यवयोः
अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः स्यात् अशिपरे इति लोपः स्यात् अशिपरे इति तथा च अत्र किं भवति हरय इह विष्णवो इह एवं श्रियाय उद्यतः गुराव उत्कः इत्यादिषु यकारस्य वकारस्य च लोपः भवति इत्यभिप्रायः। तथा च लोपे सति अर्थात शाकल्यस्य इति सूत्रे विद्यमानत्वात् शाकल्य आचार्य मतानुसारेण लोपः भवति अन्येषां मतानुसारेण लोपः न भवति इत्यभिप्रायः भवति। तथा च यदा लोपः शाकल्यमतानुसारेण लोपः भवति तदा हर इह हर येहि इति विष्ण इह इति इत्यादि रूपाणि भवन्ति। यदा तु लोपः न भवति तदा हरय इह इत्येव तिष्ठति तत्र इदानीम् आक्षेपः क्रियते भोः हर येहि इत्यवस्थायाम् अर्थात् यदा यकारस्य लोपः भवति लोपे सति तत्र गुणः स्यात् वृद्धिः स्यात् इति हर येहि इत्यत्र हरैः इति वृद्धिः स्यात् एवं विष्ण इह इत्यत्र गुणः स्यात् एवं श्रिया उद्यतः इत्यत्रापि गुणः गुरा उत्कः इत्यत्रापि गुणः स्यात् इति प्रश्ने संजाते तत्र वक्ति पूर्वत्रासिद्धम् इति लोपशास्त्रस्य असिद्धत्वात् न स्वरसन्धिः इति पूर्वत्रासिद्धम् अर्थात् इदं सूत्रं वर्तते अष्टाध्याय्यां तृतीयपादे वर्तते इदं सूत्रम् एकोनविंशसूत्रं वर्तते इदं सूत्रम् अतः तत्र गुणविधायकं सूत्रं तावत् सपादसप्ताध्याय्यां विद्यते परन्तु सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इत्युक्तत्वात् त्रिपादिषु पठितस्य लोपशाकल्यस्य इति सूत्रस्य सूत्रं विद्यते इत्येव न जानाति आद्गुणः इति सूत्रम्। अतः अनेन सूत्रेण यः लोपः कृतः सः असिद्धः अर्थात् यकारः तत्र वर्तते इत्येव सः तत्सूत्रं जानाति। अतः अनेन सूत्रेण अत्र अर्थात् आद्गुणः सूत्रेण अत्र गुणः वा अथवा वृद्धिरेचि इति सूत्रेण वृद्धिर्वा न भवति इत्यभिप्रायः। एवं हर येहि हरय येहि विष्ण इह विष्णव इह श्रिया उद्यतः श्रियायुद्यतः गुरा उत्कः गुरा उत्कः इति रूपाणि भवन्ति इत्यभिप्रायः। अनन्तरं कानि सन्ति कौस्तः इत्यत्र अतिप्रसङ्गम् आशङ्कते सः विषयः किञ्चित् अधिकं वर्तते अतः श्वः पश्यामः तद्विषयं। भवतु अद्यालम् व्यासाय भवतु श्वः चिन्तनं वदन्तु अद्य रात्रौ अहं न मिलामि भवतु।